विन्ध्य शिरोधिनि वासिनि विष्णुविलासिनि जिष्णुनुते। ஈரத்தில் கசிகின்ற நீளமான தெய்வம் அங்கங்கே இளைப்பாறி முகம் காட்டினாள். ஈரத்தில் கசிகின்ற நீளமான தெய்வம் அங்கங்கே இளைப்பாறி முகம் காட்டினாள். கற்பகத்தாயிடம் கற்பூரம் வந்தது, கற்பூரமாயில்லை உள்ளங்கள் தானது. கற்பகத்தாயிடம் கற்பூரம் வந்தது, கற்பூரம் இல்லை உள்ளங்கள் தான். கரைத்தாளே முத்துமாரி ஆசை நாடும் தேரிலேறி, கரைத்தாளே முத்துமாரி ஆசை நாடும் தேரிலேறி. இவள் பங்குனி உத்திரத்தில் பரமனை மணம் கொண்ட பார்வதி தேவிதான். வாராத நிலவையும் வரச் சொல்லி காட்டிய கடவுரின் அபிராமிதான். நாத்திகம் பேசுவோர் நாவிலும் வாழ்கின்ற நல்ல முத்து மாறிதான். இந்த தேரில் வந்த தேவதேவி மும்மூர்த்திகளையும் படைத்த முதல் சக்திதான். விரைந்தாளே முத்துமாரி தங்கத்தேரின் நீலை தேடி. விரைந்தாளே முத்துமாரி தங்கத்தேரின் நீலை தேடி. பொங்கும் கடல் கண்ட அலையாக கூடியே தாயாருடன் ஊர் கூடியே ஊர்கோலமா போகுதே, தாயாருடன் ஊர் கூடியே ஊர்கோலமா போகுதே. வந்தது வந்தது ஆடியில் வெள்ளி வேப்பிலை ஆடுது தேரினில் ஏறி, வேப்பிலை வாசத்தில் மாரியின் ஊர்வலம். மஞ்சள் மணக்குது மங்களம் பொங்குது, குங்கும சித்திர தேரில் குலுங்குது, மந்திர ஓசையில் மாமகள் ஊர்வலம். அலையாக சனம் கூடி இழுத்தாரே திருத்தேரே, அலையாக சனம் கூடி இழுத்தாரே திருத்தேரே. எங்கும் காணாத திருக்கோலமாகவே தாயாருடன் ஊர் கூடியே ஊர்கோலமா போகுதே, தாயாருடன் ஊர் கூடியே ஊர்கோலமா போகுதே. வந்தது வந்தது ஆடியில் வெள்ளி வேப்பிலை ஆடுது தேரினில் ஏறி, வேப்பிலை வாசத்தில் மாரியின் ஊர்வலம். மஞ்சள் மணக்குது நமோ நமோ சஸ்பிஞ்சராய திவித்மதேபதீனாம் பதயே நமோ நமோ பப்லுஷாய व्याधिनेनानां पदये नमो नमो हरिकेशापवीदिने पुट्टानां पदये नमो नमो भवस्य हेत्ये जगदां पदये नमो नमो रुद्राय तदापिने क्षेत्राणां पदये नमो नमो रोगिदायत्तपदये वृक्षाणां पदये नमो नमो मन्त्रिणे वाणिजाय गच्छानां पदये नमो नमो भुवन्दये वारिभट्ट ओषधीनां पदये नमो नमो उच्चे घोषाय कृते पतीनां पदये नमो नमो कृष्णवीदानदावने सत्त्वनां पदये नमः। नमः सगमानाय व्याधिनां व्याधिनीनां पदये नमो नमो ककुभाय निषङ्गिने स्तेनानां पदये नमो नमो निषङ्गिने सुमते तस्क्राणां पदये नमो नमो वञ्चदे परिवञ्चदे सायूनां पदये नमो नमो निचेरवे परिचरारण्यानां पदये नमो नमो शृगाविभ्यो जिगागुम्भ्यो मुट्टणां पदये नमो नमो असुमभ्यो नक्तभृक्तभृगधानां पदये नमो नमो उशिनिचेरगिरिञ्जालकुलिञ्जानां पदये नमो नमो इष्मभ्यो धन्वाविभ्यश्च अस्मपदिभ्यश्च ॐ नमः। नमो भवाय च रुद्राय च नमः सर्वाय च पशुपते च नमो नीलग्रीवाय च चितिगण्डाय च नमः गवर्धिने च विल्लगेचाय च नमः जगस्राट्टाय च सततन्वने च नमो गिरिजाय च चिबिभिट्टाय च नमो मीडुट्ठमाय टेट्मते च नमो हस्पाय च वामनाय च नमो बृहते च नमो य च संवृत्मने च नमो अग्र्याय च प्रथमाय च नमो आसुवेसायिधायिधिक्याय च दीभ्याय च नमः ध्याय च दीभ्याय च प्राणाय स्वाहा वानाय स्वाहा व्यानाय स्वाहा उदानाय स्वाहा समानाय स्वाहा ब्रह्मणे स्वाहा ब्रह्मणे नमः कदलीपळं महानैवेद्यं नैवेद्ययामि नैवेद्यान्तराचमनं समर्पयामि कर्पूरनीराजनम् ॐ वेदात्मनाय विद्महे हिरण्यगर्भाय धीमहि तन्नो ब्रह्म प्रचोदयात्। ब्रह्मदेवताभ्यो नमो नमः। आनन्दकोलाहलकर्पूरनीराञ्जनं सन्दर्शयामि। कर्पूरनीरार्ताचमनं समर्पयामि। रक्षां धारयामि। ॐ अष्टवर्गाय धीमहि सूर्यकलाय विद्महे तन्नो ब्रह्म प्रचोदयात्। ब्रह्मकलशेन समस्तोपचारान् समर्पयामि। नमः गणपते नमः आधारशक्तिये नमः मूलप्रदे नमः नन्दाय नमः रत्नवृद्धिभ्ये नमः रत्नवेदिकाय नमः स्वर्णनित्ये नमः साधियत्ये नमः कल्लोर्पत्ये नमः सरोरुपत्ये नमः गिराण्डकोटि ब्रह्माण्डराय रसायत्यर्थे जपे विनोयः ध्यानं भूर्भुवस्वर। ॐ अङ्गुष्ठाय नमः ह्रीं तर्जनीभ्याय नमः आमनाभ्याय नमः मध्याभ्याय नमः अनिष्ठाय नमः कनकरुद्राय नमः हृदाय नमः सरसे स्वाहा सुखाय वसडे शिववसाय गों नेत्रताय नमः अस्त्राय पडुहुम्बट् स्वाहा दिग्बन्धः भूर्भुवस्वर। धारानायक जयकरा स्वजमुखीमभिनावृक्षोगां पाणिभ्यामलिपूर्णरत्नसजगां रक्तोबलं बिभ्रतीं सौम्यां रत्नगणत्वरक्तचरणां दायेत् पराम् अम्बिकाम्। ॐ अष्टैश्वर्याय विद्महे धैर्यसुधाय धीमहि तन्नो मुत्तारम्बिकै प्रचोदयात्। ॐ द्रीं क्लीं क्लीं ऐं क्लीं श्रीं मुत्तारम्बिय वसीरुदेवाय नमो नमः। अस्मिन् प्रधानकुम्भेन परिवासगीत नागगणि देवगणि समेत श्रीमुत्तारम्बियं ध्यायामि। महामुत्तारम्बियम् आवाहयामि। भूः आवाहयामि। भुवः आवाहयामि। स्वः आवाहयामि। भूर्भुवस्वः आवाहयामि। आवाहितो भव स्थानितो भव सन्निरुतो भव अभगुण्डितो भव सुप्रीतनो वरदो भव द्रावत्यं प्रतिभायन सन्नधिं गुरु धेनुमुत्रान् प्रदर्शय महामुद्रान् प्रदर्शय सर्वेश्वराय परिवासगीत मुत्तारम्बिया आसनं समर्पयामि। शक्तिधरुण्याय सम्मोहिन्याय विद्महे जगत्कारण्याय धीमहि तन्नो मुत्तारम्बिका प्रचोदयात्। पाद्यं समर्पयामि। ॐ शक्तिधरुण्याय विद्महे शूलकस्ताय धीमहि तन्नो मुत्तारम्बिका प्रचोदयात्। अर्घ्यं समर्पयामि। ॐ शक्तिधरुण्याय विद्महे शूलकस्ताय धीमहि तन्नो मुत्तारम्बिका प्रचोदयात्। मधुवर्गं प्राशयामि। ॐ शक्तिधरुण्याय विद्महे शूलकस्ताय धीमहि तन्नो मुत्तारम्बिका प्रचोदयात्। स्नानं समर्पयामि। ॐ शक्तिधरुण्याय विद्महे शूलकस्ताय धीमहि तन्नो मुत्तारम्बिका प्रचोदयात्। स्नानानन्तराचमनीयं समर्पयामि। ॐ शक्तिधरुण्याय विद्महे शूलकस्ताय धीमहि तन्नो मुत्तारम्बिका प्रचोदयात्। वस्त्रयज्ञोपवीतौत्रे आभरणार्थपुष्पाणं समर्पयामि। ॐ शक्तिधरुण्याय विद्महे शूलकस्ताय धीमहि तन्नो मुत्तारम्बिका प्रचोदयात्। दिव्यपरिमळगन्धान् धारयामि। ॐ शक्तिः प्रचोदयात्। मुत्तारम्बिका धूपम् आग्रापयामि। ॐ द्रीं क्लीं ऐं क्लीं श्रौं क्रीं मुत्तारम्बिका वसिगुरुदेवाय सर्वेश्वरी नमो नमः। दीपं दर्शयामि। दीपानन्दराजमुनिं समर्पयामि। धूपदीपैः सकलाराधने स्फुर्जिताम्। ॐ यत्पुरुषं यततुः कदिकाव्यकल्पयन् मुखं किमस्य कौ बाहु का ऊरु बाधा उच्चयते। धूपदीपैः सकलाराधने स्फुर्जितां। भूर्भुवस्वरस्य मुखमासीत् बाहुदाजन्यकृतः ऊरु वै तदस्य यस्मै स्यः पद्भ्याभ्यं श्रोत्रो अजायत। धूपं दीपं दर्शयामि। धूपदीपार्थ आचमनीयं समर्पयामि। कदलीफलमहानैवेद्यं नैवेद्य ओं भूर्भुवस्वरं प्राणाय स्वाहा अपानाय स्वाहा व्यानाय स्वाहा उदनाय स्वाहा समानाय स्वाहा ब्रह्मणे स्वाहा। महाश्री कुंडली कदलीफल महानैवेद्य निवेदयामि। नैवेद्यान्तர आचमनीयं समर्पयामि। भूर्भुवस्वराः महाश्री देवताभ्यो नमो नमः। कर्पूर नीराञ्जनम्। सर्वस्वरूपे सर्वेशे सर्वशक्ते भयभ्ये देवी शरणा देवी दुर्गा देवी नमोऽस्तु ते। ॐ शक्तिधृण्याय विद्महे सुबलहस्ताय धीमहि तन्नो मुत्तारम्बिका प्रचोदयात्। मुत्तारम्बियानन्दकुलकल कर्पूर नीराञ्जनं दर्शयामि। कर्पूर नीरार्थ आचमनीयं समर्पयामि। रक्षान्धारयामि। मन्त्रपुष्प स्वर्णपुष्प छत्र साम्राज्य समस्तोपचारान् समर्पयामि। अनया भुजयां सुप्रसन्नतो वरदो भवधु। अग्ने नमः यमाय नमः निर्दये नमः वरुणाय नमः वायुवे नमः कुबेराय नमः ईशान नमः मध्य अग्ने नमः आत्मने नमः अन्तरात्मने नमः जीवात्मने सर्वेभ्यो ब्राह्मणेभ्यो नमो नमः। भूर्भुवस्वरम्। ॐ आज्यपात्रम् ओमकुण्डने निधाय आज्यं पूर्वयित्वा शुश्रूपेण अलङ्कृत्य गन्धं समर्पयामि। उपरि कुङ्कुमाचरणं समर्पयामि। अक्षतां समर्पयामि। प्रधान शुश्रूपेण हस्तेन निधाय उपरि शुश्रूपेण आज्यं शुश्रूपेण चित्रा एकं द्वे त्रीणि चत्वारि भूर्भुवः स्वाहा। अग्निदिग्भागं च वायुदिग्भागं भूर्भुवः स्वाहा। ईशानदिग्भागं च निर्दिग्भागं भूर्भुवः स्वाहा। भूस्वाहा भुवः स्वाहा सुभगः स्वाहा भूर्भुवः स्वाहा। प्रजापतये तन्नमः सूर्याय ओम अग्ने स्वाहा। अग्ने तन्नमः सूर्याय स्वाहा। सूर्याय तन्नमः वायुवे स्वाहा। वायुवे तन्नमः भूस्वाहा भुवः स्वाहा सुभगः स्वाहा भूर्भुवः स्वाहा। प्रजापतये तन्नमः। गुं गुरुभ्यो नमः। ॐ गणानां त्वा गणपतिं नमामहे कविं कविनामस्त्रवत्तमं ज्येष्ठराज ब्रह्मणा ब्रह्मणस्पदान शृण्वन्नोद्भीषित साधनं स्वाहा स्वाहा। ज्येष्ठराज ब्रह्मणा ब्रह्मणस्पदान शृण्वन्नोद्भीषित साधनं स्वाहा स्वाहा। गणानां त्वा गणपतिं नमामहे कविं कविनामस्त्रवत्तमं ज्येष्ठराज ब्रह्मणा ब्रह्मणस्पदान शृण्वन्नोद्भीषित साधनं स्वाहा स्वाहा। प्रचोदयात् स्वाहा स्वाहा। तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो धन्ते प्रचोदयात् स्वाहा स्वाहा। ॐ गणाधिपाय विद्महे गणेशाय धीमहि तन्नो गणेश प्रचोदयात् स्वाहा स्वाहा। ॐ गणेश गजे गणेश्वराय विद्महे गणक्रीडाय धीमहि तन्नो गणपति प्रचोदयात् स्वाहा स्वाहा। ॐ गणेश्वराय विद्महे गणक्रीडाय धीमहि तन्नो गणपति प्रचोदयात् स्वाहा स्वाहा। ॐ महाकर्णाय धीमहि गजकर्णाय विद्महे महागणपति प्रचोदयात् स्वाहा स्वाहा। ॐ एकदन्ताय विद्महे गजकर्णिकाय धीमहि तन्नो बालगणपति प्रचोदयात् स्वाहा स्वाहा। ॐ एकदन्ताय विद्महे गजकर्णिकाय धीमहि तन्नो बालगणपति प्रचोदयात् स्वाहा स्वाहा। ॐ भट् भट् हुं भट् स्वाहा। ॐ भट् भट् हुं भट् स्वाहा। ॐ भट् भट् गुं भट् स्वाहा। ॐ भट् भट् गुं भट् स्वाहा। महागणपतये तन्नमः। ओम क्रीं वराय गोत्रा गुरुम धर्मशास्त्रवे स्वाहा। ओम क्रीं रुद्राय पुत्रलाभाय चतुर्नाथने मदगतवागनाय महाशास्त्रे नमो नमः स्वाहा। ओम क्रीं वराय गोत्रा गुरु महाधर्मशास्त्रवे स्वाहा स्वाहा। ओम पौत्राय मे तन्नो शास्ता प्रचोदयादे स्वाहा स्वाहा। सर्वत्र गोदे धर्मदाता वेदन्नमः। ओम त्र्यंबकं यजामहे सुगन्धिं पट्टिवर्धनां मृपार्गमिनां मृत्योमोटिगमामृता स्वाहा स्वाहा। ओम भूर्भुवस्वरं भूर्भुवस्वरं भूर्भुव स्वाहा। सुगन्धिं पट्टिवर्धनां मृपार्गमिवन्दनां मृत्योर्मोटिगमामृता स्वाहा स्वाहा। ओम त्र्यंबकं यजामहे सुगन्धिं पट्टिवर्धनां उर्वारुकमिव मृत्योर्मोक्षीगमामृता स्वाहा स्वाहा। ओम त्र्यंबकं यजामहे सुगन्धिं पट्टिवर्धनां ओम मृत्योर्मोक्षीगमामृतादे स्वाहा। ओम नारायण यजामहे सुगन्धिं पट्टिवर्धनां उर्वारुकमिव मृत्योर्मोक्षीगमामृता स्वाहा स्वाहा। ओम नारायणा वित्ने विष्णुस्वरूपादिमे तन्नो பெருமாள் பிரச்சோதயாதே स्वाहा स्वाहा। ओम त्र्यंबकं यजामहे सुगन्धिं पट्टिवर्धनां उर्वारुकमिव मृत्योर्मोक्षीगमामृता स्वाहा स्वाहा। ओम नारायणा वित्ने विष्णुस्वरूपादिमे तन्नो பெருமாள் பிரச்சோதயாதே स्वाहा स्वाहा। ओम श्रीकृष्णाय गोविंदाय गोपीजनवल्लभाय वराय परमराय परमात्मने पराकर्म मंत्र यंत्र औषधात्र त्राणि समग्र मृत्योर्मोक्षय मोक्षय। ओम नमः भवते महादोट्नाय दीप्रे ज्वालापदोपणाराम ब्रह्मणे वरजय जय स्वाहा स्वाहा। ओम नारायणाय विद्महे विष्णुस्वरूपाय तन्नो विष्णु प्रचोदयादे स्वाहा स्वाहा। ओम क्रीं नमः शिवाय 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 स्वाहा। ओम क्रीं नमः शिवाय। ओम रुद्राय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। ओम नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्। महालक्ष्म्याय विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात्। ओम वरदाय विद्महे गोपुत्राय धीमहि तन्नो शास्ता प्रचोदयात्। ओम रुद्रः प्रचोदयात्। ओम श्री सद्गुरुवे महालक्ष्मीमूर्तये स्वाहा। सद्गुरुवे महालक्ष्मीमूर्तये स्वाहा। ईशानमूर्ति स्वाहा। ईशानमूर्तिरे स्वाहा। ईशानमूर्तिरे स्वाहा। ओम श्री मंत्रमूर्तीश्वराय स्वाहा। मंत्रमूर्तीश्वराय नमो नमः। भू स्वाहा भुव स्वाहा स्वर स्वाहा भूर्भुव स्वाहा प्रजापतये नमः। ओम रुद्राय सर्वपक्षाय मयि धन्नागण प्रचोदयात्। रुद्राय सर्वपक्षाय मयि धन्नागण प्रचोदयात् स्वाहा। ओम आंजनेय विद्महे रामदूताय धीमहि तन्नो हनुमान् प्रचोदयात् स्वाहा स्वाहा। பூர்ணாகுதி இடப்படுகிறது. ஓம் சத்யோ ஜாதம் பிரபத்யாமி சத்யோ ஜாதாவதை நமோ நமः. பவே பவே நாதி பவே பவஸ்பவாம் பவோர்பவாய நமः. வாமதேவாய நமோ ஜேஷ்டாய நம ஸ்ரேஷ்டாய நமோ ருத்ராய நமோ காலாய நம கலவிகரணாய நமோ பலவிகரணாய நமோ பலாய நமோ பலப்பிரதவதனாய நமோ சர்வபூதவதனாய நமோ மனோன்மனாய நமோ நமக. கோரேभ्यो கோரேभ्यो கோர கோரேभ्य சர்வேभ्यो சர்வதர்வேभ्यो நமஸ்தே திருதரருவேभ्य தத்புருஷாய வித்மகே மகாதேவாய திவை